राधे कृष्ण। हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे। गोपिका जीवनस्मरणं கோவிந்தா கோவிந்தா. கூடுமான வரைக்கும் தர்ப்பணம் பண்ணும்போது எந்த ஒரு மாலையும் போட்டுக்கக்கூடாது. சொர்ணம் போட்டுக்கலாம், தப்பு இல்லை. பாக்கி எந்த வித மாலையும் போட்டுக்கக்கூடாது. அதே மாதிரி எத்தனை தேவதைகள் அனுகிரகம் இருந்தாலும் பித்ரு தேவதைகளுடைய அனுகிரகம் இருந்தால் தான் எல்லாரும் க்ஷேமமாக இருக்க முடியும். அதனால் அப்பா இல்லாதவா எல்லாருமே தர்ப்பணம் பண்ணி ஆகணும், அவசியம் பண்ணணும். அதில் சில பேருக்கு அம்மா இருப்பா, சில பேருக்கு அம்மா இருக்க மாட்டா. அதனால் இப்போ நான் இந்த தர்ப்பண வீடியோ எடுக்கிறது வந்து அப்பா இல்லாதவா, அம்மா இருக்கிறவா, அம்மா இல்லாதவா, அவளுக்காக மெயினாக இந்த தர்ப்பணம் வீடியோ எடுத்து போடுறேன், காமனாக பண்ணுறதுனால. இதில் விசேஷமாக யாராவது இருக்கா அப்படின்னாக்க நீங்கள் அவாத்து வாத்தியாருக்கு, உங்கள் ஆத்து வாத்தியாருக்கு ஃபோன் பண்ணிவிட்டு கேட்டேன்னாக்கா அதில் ஏதாவது வித்தியாசம் இருந்தால் அவர் சொல்லித் தருவார். ராதே கிருஷ்ணா. ஓம் சதஞ்சீவேம சரதஸ்ஸ வீராः தீர்காயுஷ்யமஸ்து. ஆஜனம் நீங்கள் அச்சுதாய நமஹ. அச்சுதாய நமஹ. அனந்தாய நமஹ. கோவிந்தாய நமஹ. கேசவா நாராயண மாதவா கோவிந்தா விஷ்ணு மதுசூதனா திரிவிக்ரமா வாமனா ஸ்ரீதரா ரிஷிகேஷா பத்மநாபா தாமோதரா. பவித்திரத்தை கையில் போட்டுங்கோ, ரெண்டு தப்பியை காலு கீழே போட்டுங்கோ, கையில் அம்மிங்கோ, ரெண்டு தப்பியை கையில் அடிக்கிங்கோ, சொல்லிங்கோ. சுக்லாம் வரதரம் விஷ்ணும். சுக்லாம் வரதரம் விஷ்ணும். சசிவர்ணம் சதுர்புஜம். சசிவர்ணம் சதுர்புஜம். பிரசன்னவதனம் ध्यायेत्. பிரசன்னவதனம் ध्यायेत्. சர்வவிக்னோபசாந்தயே. சர்வவிக்னோபசாந்தயே. ஓம் பூः ஓம் புவः ஓம் சுவः ஓம் மகः ஓம் ஜனः ஓம் தபः ஓம் சத்யம் ஓம் தத்சவிதுர்வரேண்யம் भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. ओमापः ज्योतिरसः अमृतं ब्रह्म भूर्भुवस्वरों ममोपात्त. ममोपात्त. समस्त. समस्त. दुरितक्षयद्वारा. दुरितक्षयद्वारा. श्री परमेश्वर. श्री परमेश्वर. प्रीत्यर्थं. प्रीत्यर्थं. तदेव लग्नं. तदेव लग्नं. सुदिनं तदेव. सुदिनं तदेव. ताराबलं. ताराबलं. चन्द्रबलं. चन्द्रबलं. तदेव. तदेव. विद्याबलं. विद्याबलं. दैवबलं. दैवबलं. तदेव. तदेव. लक्ष्मीपतेः. लक्ष्मीपतेः. अङ्घ्रियुगम्. अङ्घ्रियुगं. स्मरामि. स्मरामि. अपवित्रः. अपवित्रः. पवित्रो वा. पवित्रो वा. सर्वावस्थान्. सर्वावस्थान्. गतोऽपि वा. गतोऽपि वा. यस्मरेत्. यस्मरेत्. पुण्डरीकाक्षं. पुण्डरीकाक्षं. सबाह्य. सबाह्य. अभ्यन्तरः. अभ्यन्तरः. शुचिः. शुचिः. मानसं. मानसं. वाचिकं पापं. वाचिकं पापं. कर्मणा. कर्मणा. समुपार्जितं. समुपार्जितं. श्रीराम. श्रीराम. स्मरणेनैव. स्मरणेनैव. व्यपोहति. व्यपोहति. न संशयः. न संशयः. श्रीराम. श्रीराम. राम राम. राम राम. तिथिर्विष्णुः. तिथिर्विष्णुः. तथा वारः. तथा वारः. नक्षत्रं. नक्षत्रं. विष्णुरेव च. विष्णुरेव च. योगश्च. योगश्च. करणं चैव. करणं चैव. सर्वं. सर्वं. विष्णुमयं जगत्. विष्णुमयं जगत्. श्रीगोविन्द. श्रीगोविन्द. गोविन्द गोविन्द. गोविन्द गोविन्द. अद्य श्री. अद्य श्री. भगवतः. भगवतः. महापुरुषस्य. महापुरुषस्य. विष्णोः. विष्णोः. आज्ञया. आज्ञया. प्रवर्तमानस्य. प्रवर्तमानस्य. आद्य ब्रह्मणः. आद्य ब्रह्मणः. द्वितीय परार्धे. द्वितीय परार्धे. श्वेतवराह. श्वेतवराह. कल्पे. कल्पे. वैवस्वत. वैवस्वत. मन्वन्तरे. मन्वन्तरे. अष्टाविंशति. अष्टाविंशति. तमे. तमे. कलियुगे. कलियुगे. प्रथमे पादे. प्रथमे पादे. जम्बूद्वीपे. जम्बूद्वीपे. भारतवर्षे. भारतवर्षे. भरतखण्डे. भरतखण्डे. मेरोः. मेरोः. दक्षिणे पार्श्वे. दक्षिणे पार्श्वे. शकाब्दे. शकाब्दे. अस्मिन्. अस्मिन्. वर्तमाने. वर्तमाने. व्यवहारिके. व्यवहारिके. प्रभवादि. प्रभवादि. षष्टि. षष्टि. संवत्सराणां. संवत्सराणां. मध्ये. मध्ये. क्रोधि नाम. क्रोधि नाम. संवत्सरे. संवत्सरे. उत्तरायणे. उत्तरायणे. हेमन्त ऋतौ. हेमन्त ऋतौ. मकरमासे. मकरमासे. कृष्णपक्षे. कृष्णपक्षे. प्रथमायां. प्रथमायां. पुण्यतिथौ. पुण्यतिथौ. वासरः. वासरः. भौमवासर. भौमवासर. युक्तायां. युक्तायां. पुनर्वसु नक्षत्र. पुनर्वसु नक्षत्र. उपरि. उपरि. पुष्य नक्षत्र. पुष्य नक्षत्र. युक्तायां. युक्तायां. विष्णुयोग. विष्णुयोग. विष्णुकरण. विष्णुकरण. एवं गुण. एवं गुण. विशेषण. विशेषण. विशिष्टायां. विशिष्टायां. अस्यां. अस्यां. वर्तमानायां. वर्तमानायां. प्रथमायां. प्रथमायां. पुण्यतिथौ. पुण्यतिथौ. பூணில் இடம் போட்டுங்க. आचार्यादि आचार्यादि उत्तरायण उत्तरायण पुण्यकाले पुण्यकाले मकररवि संक्रमणश्राद्धं हिरण्यरूपेण अद्य करिष्ये तदङ्गं तिलतर्पणं च करिष्ये। அப்படியே அந்த பக்கம் போட்டுருங்க, எல்லாம் எடுத்து போடுங்க. சொல்லுங்க. ஆச்சாரியாதி आचार्यादि वर्गद्वय पितृभ्यो नमः सकलाराधनैः स्वर्चितं। दक्षिणे கையில எடுத்துங்க. हिरण्यगर्भ गर्भस्थं हेमबीजं विभावसोः अनन्त पुण्यफलदं अतश्शान्तिं प्रयच्छ मे इदं हिरण्यं उत्तरायण पुण्यकाले मकररवि संक्रमणश्राद्ध प्रतिनिधि यत्किञ्चित् हिरण्यं आचार्यादि वर्गद्वय प्रीतिं कामयमानः तुभ्यमहं सम्प्रददे। அப்படியே அந்த கீழே வச்சிருங்க. ஓம் தத்சதே. ஓம் தத்சதே. பூண்ல வளம் போட்டுங்க. देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमस्वधायै स्वाहायै नित्यमेव नमो नमः। यानि कानि च पापानि जन्मान्तर कृतानि च तानि तानि विनश्यन्ति प्रदक्षिण पदे पदे। பூண்ல இடம் போட்டுங்கோ. எல்லாம் எடுத்துங்கோ. சொல்லுங்க. ஆயாத பிதரஹ சௌம்யா கம்பீரைः पतिभिः पूर्व्यैः प्रजाम् अस्मभ्यं ददतो रयिञ्च दीर्घायुत्वञ्च शत शारदञ्च अस्मिन् कूर्चे आचार्यादि वर्गद्वय पितरेण எல்லாம் மறிச்சு போடுங்க. ஆவாகயாமி இதமாசனம் எல்லாம் எடுத்து போடுங்க. திலாதி சகலாராதனை ஸ்வர்ச்சிதம். இந்த உத்தரணியை எடுத்து அதில் வச்சுக்கோங்க, மிதக்காம இருக்கணும். தர்ப்பணம் பண்ணிக்கோங்க. 3 தடவை பண்ணணும். पितॄन् सुधानमस्तर्पयामि पितॄन् सुधानमस्तर्पयामि पितॄन् सुधानमस्तर्पयामि पितामहान् सुधानमस्तर्पयामि पितामहान् सुधानमस्तर्पयामि पितामहान् सुधानमस्तर्पयामि प्रपितामहान् सुधानमस्तर्पयामि प्रपितामहान् सुधानमस्तर्पयामि प्रपितामहान् सुधानमस्तर्पयामि அம்மா இருக்கிறவெல்லாம் நீங்க. पितामही सुधानमस्तर्पयामि पितामही सुधानमस्तर्पयामि पितामही सुधानमस्तर्पयामि पितुः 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 प्रपितामही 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 सुधानमस्तर्पयामि அம்மா இல்லாத வரலாம் நீங்க. மாத்ரு சுதானமஸ்தர்ப்பயாமி மாத்ரு சுதானமஸ்தர்ப்பயாமி மாத்ரு சுதானமஸ்தர்ப்பயாமி மாத்ரு சுதானமஸ்தர்ப்பயாமி மாத்ரு சுதானமஸ்தர்ப்பயாமி மாத்ரு சுதானமஸ்தர்ப்பயாமி பிதாமஹி சுதானமஸ்தர்ப்பயாமி பிதாமஹி சுதானமஸ்தர்ப்பயாமி पितामही सुधानमस्तर्पयामि पितामही सुधानमस्तर्पयामि पितामही सुधानमस्तर्पयामि पितामही सुधानमस्तर्पयामि प्रपितामही सुधानमस्तर्पयामि पितामही सुधानमस्तर्पयामि प्रपितामही सुधानमस्तर्पयामि पितामही सुधानमस्तर्पयामि प्रपितामही सुधानमस्तर्पयामि पितामही सुधानमस्तर्पयामि। मातामहान् सुधा नमस्तर्पयामि। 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 मातुः पितामहान् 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 सुधा नमस्तर्पयामि। मातुः प्रपितामहान् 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 सुधा नमस्तर्पयामि। मातामही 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 सुधा नमस्तर्पयामि। मातुः पितामही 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 सुधा नमस्तर्पयामि। मातुः प्रपितामही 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 सुधा नमस्तर्पयामि। आचार्यान् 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 सुधा नमस्तर्पयामि। आचार्यपत्नी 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 सुधा नमस्तर्पयामि। गुरून् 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 सुधा नमस्तर्पयामि। गुरुपत्नी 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 सुधा नमस्तर्पयामि। सखीन् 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 सुधा नमस्तर्पयामि। सखीपत्नी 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 सुधा नमस्तर्पयामि। ज्ञातीन् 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 सुधा नमस्तर्पयामि। ज्ञातिपत्नी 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 सुधा नमस्तर्पयामि। अमात्यान् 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 सुधा नमस्तर्पयामि। अमात्यपत्नी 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 सुधा नमस्तर्पयामि। सर्वाः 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 सुधा नमस्तर्पयामि। सर्वान् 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 सुधा नमस्तर्पयामि। ऊर्जं वहन्तीः। ऊर्जं वहन्तीः। अमृतं अमृतं घृतं घृतं मधुपयः मधुपयः कीलालं कीलालं परिश्रुतं परिश्रुतं सुधास्त सुधास्त तर्पयतु मे पित्रेण पित्रेण तृप्यता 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 तृप्यता. அக்கௌண்ட்ல சரியா போட்டுங்க சொல்லுங்க. தேவதாभ्यः देवताभ्यः पितृभ्यश्च पितृभ्यश्च महायोगिभ्यः महायोगिभ्यः देव च नमस्वधायै नमस्वधायै स्वाहायै स्वाहायै नित्यमेव नित्यमेव नमो नमः नमो नमः. यानि कानि च पापानि पापानि जन्मान्तर जन्मान्तर कृतानि च तानि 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 विनश्यन्ति विनश्यन्ति प्रदक्षिण प्रदक्षिण पदे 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 अभिवादये अभिवादये. உங்களை இடம் போட்டுங்க, எல்லாம் எடுத்துங்க சொல்லுங்க. ஆயாத பிதரஹ ஆயாத பிதரஹ சௌம்யா சௌம்யா கம்பீரைஹ கம்பீரைஹ பதிபிஹ பதிபிஹ பூர்வ்யைஹ பூர்வ்யைஹ பிரஜாம் अस्मभ्यं ददतोरयिञ्च दीर्घायुत्वं च शतशारदं च अस्मात् कूर्चात् आचार्यादि वर्गद्वय पितरेण यथास्थानं प्रतिष्ठापयामि। இந்த எல்லாம் போட்டுருங்கோ. சோபனார்த்தே க்ஷேமாய புனராகமனாய ச. அந்த கீழே உள்ள குறிச்சத்தை கரெக்டாக ஒத்துக்குங்கோ. எள்ளு எல்லாத்தையும் எடுத்துங்கோ. சொல்லுங்க. ஏஷான்ன மாதா ந பிதா ந பந்துஹ நான்ய கோத்ரிணः ते सर्वे तृप्तिमायान्तु मयोत्सृष्टैः कुशोदकैः तृप्यता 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 तृप्यता। எல்லாத்தையும் விட்டுருங்க. கையில் எள்ளு இல்லை, அதுக்கு பார்த்துக்கோங்க. ஸ்பூனில் சரியாக போட்டுக்கோங்க. இந்த பவித்திரத்தை கரெக்டாக ஊற்ற கூட ஆஜமனம் பண்ணிங்க. கையில் ஜலம் விட்டுங்க. காயேன வாச்சா மனசா இந்திரியைர்வா புத்தியாத்மனா வா பிரகிருதே ஸ்வபாவாத் கரோமி யத்யத் சகலம் பரஸ்மை ஸ்ரீமதே நாராயணாயேதி சமர்ப்பயாமி மயா கிருதமிதம் மம वर्गद्वय पितॄन् उद्दिश्य दर्शश्राद्ध आख्यं कर्म ओम तत्सत् தரையில விட்டுருங்க. பிரம்மார்ப்பணமஸ்து ஜனம் விட்டு விடுங்க. வாசுதேவார்ப்பணமஸ்து கிருஷ்ணார்ப்பணமஸ்து கிருஷ்ண கிருஷ்ண கிருஷ்ணா கிருஷ்ண கிருஷ்ண.